देवीमात्म्यम् अथ तृतीयोऽध्यायः ध्यानम्। ॐ उद्यद्भानुसहस्रकान्तिम् अरुणक्षौमाम् शिरोमालिकाम् रक्तालिप्तपयोदराम् जपवतीम् विद्यामवीतिम् वरम् हस्ताब्जैर्दधतीम् त्रिनेत्रविलसत् वक्त्रारविन्दश्रियम् देवीं बद्धहिमांशुरत्नमुकुटां वन्दे अरविन्दस्थिताम्। ॐ ऋषिरुवाच निरण्यमानं तत्सैन्यम् अवलोक्य महासुरः सेनानीशिक्षुरकोपात् ययो योद्धुमथाम्बिकां स देवीं सरवश्येन ववर्ष समरे सुरः तथा मेरुगिरे शृङ्गम् तोयवर्षेण तोयदः तच्च चित्वा ततो देवी लीलयैव सर्वोत्तरान् जग्जानतुरगान् बाणैः यन्तारं चैव वाजिनां चिच्छेदश धनुःसद्य गजं चापि समुत्थितं दिव्याज चैव गात्रेषु छिन्न दण्डानमासुगैः तच्छिन्न दण्डवाविरतो हतासो हतसारथिः अद्य दावत तां ते देवी खड्गचर्मधरोऽसुरः सिंहमावत्य खड्गेन शीर्षधारेण मूर्धनि आजगानभुजे सव्ये देवीमत्यतिवेगवान् तस्या खड्गो भुजं प्राप्य पपालल्पनन्दन ततो जग्राहशूलं स कोपाधर्मलोचनः शिक्षेप च ततस्तत्तु भद्रकाल्या महासुरः प्रज्वल्यमानं तेजोभिः रविबन्धगाम्बरत् दृष्ट्वा तदा पतच्छूलं देवी शूलमंसत तच्छूलं सतजातेन नीतं स च महासुरः हते तस्मिन् महावीर्ये भविष्यस्य समूपतौ आजगामव्यारूढः सामरसिद्धसाधनः सोऽपि शक्तिं ममोच देव्यास्तामम्बिका धृतम् ओङ्काराभिरतां भूमौ पातयामास निष्प्रभां भग्नां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वितः शिच्छेदचामरशूलं बाणैः सदति साक्षिणत् हतः सिंहसमुत्पत्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युयुधे तेनोच्चैर्दशारिणा युध्यमानो ततस्तौ तु तस्मान्नागान्महीं गतौ सीदाप्य अतिशब्दौ प्रहारयतिदारुणैः ततो वेगात्पत्य निपत्य च मृगारिणा करप्रहारेण शिरश्चामरस्य पृथक् कृतम् उदग्रस्य रणे देव्या शिलावृक्षादिभिरत दन्तमुष्टिकलैश्चैव करालस्य निपातितः देवी क्रुद्धा गता पातैः चूर्णयामास चोदतम् भास्करं बिन्दिपालेन बाणैः ताम्रं ततां ततम् उग्रास्य मुग्रवीर्यं च तथैव च महावनुं पिन्नेत्राच्च त्रिशूलेन जगान परमेश्वरी विडालस्यासिनाकायात् पातयामास वै शिरः दुर्धरं दुर्मुखं चोभो सरैर्निन्येयमक्षयम् एवं संक्षीयमाने तु ससैन्ये महिषासुरः मानुषेण स्वरूपेण त्रासयामास तान् गणान् कांस्थिकुण्डप्रहारेण कुरच्छेपै सतापरान् दाङ्गूलताडिकां सान्यान् शृङ्गाभ्यां च उदारितान् वेगेन कांसितपरान् नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामास भूतले निपात्य प्रमथानीकम् अभ्यधावत सोऽसुरः सिंहम् अन्तुं महादेव्याः कोपं चक्रे ततोऽम्बिका सोऽपि कोपान् महावीर्यः कुरच्छिन्नमहीतलः शृङ्गाभ्यां पर्वतानुष्ठां शिरशिक्षेप चननाद च वेगभ्रमणविक्षुण्णा महीतस्य विशीर्यत लाङ्गूल्यान अतच्छब्दिः प्लावयामास सर्वतः दुतशृङ्ग विभिन्नाश्च खण्डखण्डं ययुर्गणाः तासानीलास्ता ततसो निपेतुर्नभसोऽचलाः इति क्रोधसमात्मार्थम् आपतन्तं महासुरम् विश्वासा चण्डिका कोपम्
तद्वदाय कदा करोत् सा चित्वा तस्य वैपासं सम्बबन्धमहासुरं तत्याजमाभिसंरूपं सोऽपि बद्धो महामृदे ततः सिंहो अभवत् सद्यो यावत् तस्याम्बिका शिरः छिन्नति तावत् पुरुषः तद्पाणिरदृश्यत तत एव सुपुरुषं देवी चित्तेत सायकैः तं खड्गशर्मणा सार्धं ततः सोऽभून्महागजः करेण च महासिंहं तं सकर्षगर्जत कर्षतस्तु करं देवी तद्येन निरकिंसत ततो महासुरो भूयो मारुषं वपुरासितः तथैव शोभयामास त्रैलोक्यं सचराचरम् ततः क्रुद्धा जगन्नाथा चण्डिकापानमुत्तमं तपो पुनः पुनश्चैव जगासारुणलोचना ननर्दत्तासुरसोऽपि बलवीर्यमधोद्युतः ईशानाभ्यां च शिक्षेद चण्डिकां प्रतिभूधरान् शासकान् प्रहितां स्वेन चूर्णयन्ति शरोत्करैः उवाच तं मदोद्धूत मुखरागाकुलाक्षरं देवी उवाच गर्ज गर्ज क्षणं मूढ मधु यावत् उदाम्यहं मया त्वयि अतेत्रैव गर्जिष्यन्त्यासु देवताः ऋषिरुवाच एवमुक्त्वा समुत्पत्य सारूढातं महासुरं पादेनाक्रम्य कण्ठे च शूलैनैनमताडयत् ततः सोऽपि पदाक्रान्तः तया निजमुखात् ततः अर्धनिष्ठान्त एव आसीत् देव्या वीर्येण संवृतः अर्धनिष्ठान्त एवासौ विद्यमानो महासुरः तया महासिना देव्या सुरस्थित्वा निपातितः ततो महाभारतं सर्वं दैत्यसैन्यं ननाशर्तरत् प्रकर्षन्त परं जग्मुः सकला देवतागणाः पुष्टुष्टां सुरादेवी सगदिर्महर्षिभिः जगत्कन्दर्भपतयो नन्दुसुसाप्सरो गणाः ओम जय जय श्री मार्कंडेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये महिषासुरवधो नाम तृतीयोऽध्यायः सर्वं जगदम्बार्पणमस्तु।